विधिता किल शास्त्रसुधा जलदे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिक मे शरणम् करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम् रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिक मे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीव विवेकविदं भवशङ्करदेशिक मे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिक मे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिक मे शरणम् जगतीमवितुं कलिताकृतयो विरचन्ति महामहसाश्चलतः अहिमांसुरिवात्र विभासि गुरो भवशङ्करदेशिक मे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतां मयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिक मे शरणम् विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विदेहि कृपां सहजां भवशङ्करदेशिक मे शरणम्।